यो वै देवं महादेवं। यो वै देवं महादेवं। यो वै देवं महादेवं। प्रणवं परमेश्वरं। प्रणवं परमेश्वरं। प्रणवं परमेश्वरं। सर्वेदैश्च यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु। प्रयतः प्रणवोऽङ्कारम्। प्रयतः प्रणवोऽङ्कारम्। प्रयतः प्रणवोऽङ्कारम्। प्रणवं पुरुषोत्तमम्। प्रणवं पुरुषोत्तमम्। प्रणवं पुरुषोत्तमम्। ओंकारं प्रणवात्मानम्। ओंकारं प्रणवात्मानम्। ओंकारं प्रणवात्मानम्। तन्मे मनः शिवसङ्कल्पमस्तु। योऽसौ सर्वेषु वेदेषु। योऽसौ सर्वेषु वेदेषु। योऽसौ सर्वेषु वेदेषु। पठ्यते ह्यज ईश्वरः। पठ्यते ह्यज ईश्वरः। पठ्यते ह्यज ईश्वरः। अकायो निर्गुणो ह्यात्मा। अकायो निर्गुणो ह्यात्मा। अकायो निर्गुणो ह्यात्मा। तन्मे मनः शिवसङ्कल्पमस्तु। गोभिर्जुष्टं धनेन। गोभिर्जुष्टं धनेन। गोभिर्जुष्टं धनेन। ह्यायुषा च। ह्यायुषा च। ह्यायुषा च। बलेन च। बलेन च। बलेन च। प्रजया पशुभिः पुष्कराक्षम्। प्रजया पशुभिः पुष्कराक्षम्। प्रजया पशुभिः पुष्कराक्षम्। तन्मे मनः शिवसङ्कल्पमस्तु। कैलासशिखरे रम्ये। कैलासशिखरे रम्ये। कैलासशिखरे रम्ये। शङ्करस्य शिवालये। शङ्करस्य शिवालये। शङ्करस्य शिवालये। देवतास्तत्र मोदन्ते। देवतास्तत्र मोदन्ते। देवतास्तत्र मोदन्ते। तन्मे मनः शिवसङ्कल्पमस्तु। त्र्यम्बकं यजामहे। त्र्यम्बकं यजामहे। सुगन्धिं पुष्टिवर्धनम्। सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान्। उर्वारुकमिव बन्धनान्। मृत्योर्मुक्षीयमामृतात्। मृत्योर्मुक्षीयमामृतात्। तन्मे मनः शिवसङ्कल्पमस्तु। विश्वतश्चक्षुरुत। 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 विश्वतोमुखो। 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 विश्वतोहस्त। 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 उत विश्वतस्पात्। उत विश्वतस्पात्।
उत विश्वतस्पात् संबाहुभ्यां नमति संबाहुभ्यां नमति संबाहुभ्यां नमति संपतत्रैर्द्यावा पृथिवी जनयन्देव एकस् तन्मे मनः शिव संकल्पमस्तु चतुरो वेदानधीयीत सर्वशास्त्रमयं विदुः इतिहास पुराणानां तन्मे मनः शिव संकल्पमस्तु मानो महान्तमुत मानो अर्भकं मान उक्षन्तम् उत मान उक्षितम् मानो वधीः पितरं मोत मातरम् प्रियामानस्तनुवो रुद्ररीरिषस् तन्मे मनः शिव संकल्पमस्तु मानस्तोकेतनये मान आयुषी मानो गोषो मानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधीर् हविष्मन्तो नमसा विधेमते तन्मे मनः शिव संकल्पमस्तु ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षम् विश्वरूपाय वै नमो नमस् तन्मे मनः शिव संकल्पमस्तु कद्रुद्राय प्रचेतसे मीढुष्टमायतव्यसे वोचे मशन्तमगं हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनः शिव संकल्पमस्तु
ब्रह्मज्ञानम् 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 प्रथमं पुरस्ताद् विसीमतः सुरुचो वेन आवह सबुध्निया उपमा अस्य विष्टास् सतश्च योनिम् असतश्च विवस् तन्मे मनः शिव संकल्पमस्तु यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिव संकल्पमस्तु यस्य विश्व उपासते प्रशिशं यस्य देवाः यस्य छायामृतम् यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिव संकल्पमस्तु यो रुद्रो अग्नौ यो अप्सुय ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिव संकल्पमस्तु गन्धद्वारां दुराधर्षाम् नित्यपुष्टाङ्करीषिणी
ईश्वरीगं सर्वभूतानां ईश्वरीगं सर्वभूतानां ईश्वरीगं सर्वभूतानां तामिहोपह्वये श्रियं तामिहोपह्वये श्रियं तामिहोपह्वये श्रियं तन्मे मनः शिवसङ्कल्पमस्तु य इदगं शिवसङ्कल्पगं य इदगं शिवसङ्कल्पगं य इदगं शिवसङ्कल्पगं सदाध्यायन्ति ब्राह्मणाः सदाध्यायन्ति ब्राह्मणाः सदाध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति मोक्षं गमिष्यन्ति मोक्षं गमिष्यन्ति तन्मे मनः शिवसङ्कल्पमस्तु हृदयाय नमः हृदयाय नमः।